नमः। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। अथ षोडशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। अभयं सत्त्वसंशुद्धिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् माधवं हीरचापलम् तेजक्षमाधुतिशौच भद्रवो नातिमानिता भवन्ति सम्पदं दैवी भविजातस्य भारत दम्भोदर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मासु च सम्पदं दैवी अभिजातोऽसि पाण्डव भूत सर्गो लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरश प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरणीश्वरम् अपरस्परसम्भूतम् किमन्यत्कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानल्पबुद्धयः प्रभवन्त्युग्रकर्माण जयाय जगतो हितः काममाश्रित्य दुष्पूरम् ब्रह्ममानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रतः चिन्ताम परिमेयाञ्च प्रलयान्तामुपाश्रिता कामोपभोगपरमा एतावदिति निश्चितः आशापाशशतैर्बद्धा कामक्रोधपरायणः ईहन्ते कामभोगार्थ अन्यायेनार्थसञ्चया इदमद्य मया लब्ध्वा इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुः अनिशे चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी अद्योऽपि जनवानस्मि पुण्योऽस्ति सदृशो मया यक्षे गास्यामि मोदिष्य
चित्तज्ञानविमोहिता अनेक चित्त विभ्रांता अनेक चित्तविभ्रान्ता मोहजालसमावृता मोहजालसमावृता प्रसक्ता कामभोगेषु प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसंभाविता स्तब्धा आत्मसंधाविता स्तब्धा धनमानमदान्विता धनमानमदान्विता यजन्ते नाम यज्ञेस्ते यजन्ते नाम यज्ञेस्ते दम्भेनाविधिपूर्वकम् दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता कामं क्रोधं च संस्थितः मामात्मपरदेहेषु मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकः प्रद्विषन्तोऽभ्यसूयकः तानहं द्विषतः क्रूरा तानहं दिशतक्रूरा संसारेषु नराधमा संसारेषु नराधमा क्षिपाम्यजश्रमशुभा कृपाम्यश्रमशुभा आसुरीष्वेव योनिषु आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस् कामक्रोधस्तथा लोभस् तस्मादेतत्त्रयं त्यजेत् तस्मादेतं त्रयं त्यजेत् एतैर्विमुक्तं कौन्तेय एते मुक्तकौन्तेय तमोद्वारे स्त्रिभिर्नरः तमोद्वारे श्रीभिर्नरः आचरत्यात्मनः श्रेयस् आचरेत्यात्मनः श्रेयः ततो याति परां गतिम् ततो याति परां गतिम् यस्यास्त्रविधिमुत्सृज्य येषाश्रमुधिमुत्सृज्य वर्तते कामकारतः वर्तते कामकारतः न स सिद्धिमवाप्नोति न स सिद्धिमवाप्नोति न सुखं न परां गतिम् न सुखं न परां तस्माच्छास्त्रं प्रमाणं ते तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि कर्म कर्तुमिहारसि कर्म कर्तुमिहार्हसि कर्म कर्तुमिहारसि ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः नाम षोडशोऽध्यायः।